कृष्णाय भूतले श्रीमते भक्तिवेदान्त स्वामिनित्य नमस्ते सरस्वती गौरवाणी प्रचारे निर्विशेष शून्यवादी जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत श्रीवासादि हरे कृष्ण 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 हरे राम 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 हरे बोलिए कृष्ण कृष्ण हरे Krishna Krishna Hare Ram
अभिमानयन्तम् लक्ष्मीसहस्रकवचं प्रसेव्यमानम् गोविन्दमादिपुरुषं तमहं भजामि वेणुत्वनन्तमरविन्ददलायताक्षम् बर्हावतं समसिताम्बुधसुन्दराङ्गम् कन्दर्पकोटिकमनीयविशेषशोभम् गोविन्दमादिपुरुषं तमहं भजामि आलोलचन्द्रवसद्वनमाय वंशी रत्नाकरप्रणयकेलिकलाविलासम् श्यामं त्रिमङ्गलविमन्यतप्रकाशम् गोविन्दमादिपुरुषं तमहं भजामि अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति मान्ति कलयन्ति चिरं जगन्ति आनन्दसिंहय सदुज्ज्वल विग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं हृदयोत्तमं च वेदेषु दुर्लभमदुर्लभमात्मभक्तो गोविन्दमादिपुरुषं तमहं भजामि तास्तु कोटिशतवत्सरसम्प्रगम्यो वायो रथापि मनसो मुनिपुङ्गभाना सोऽप्यस्ति यज्ञपदसिंहविचिन्त्यतत्त्वे गोविन्दमादिपुरुषं तमहं भजामि एकोऽप्यसौरचरितं जगदन्यकोटिं यच्चक्तिरस्ति जगदन्तजयाय ग्रन्थः अन्नान्तरस्य परमाणुचयान्तरस्थम् गोविन्दमादिपुरुषं तमहं भजामि यद्भावभावितधियो मनुजास्तथैव सम्प्राप्य रूपमहिमाशकयानभूषणम् श्रुतेरेव निगमं प्रतितरस्तु भक्ति गोविन्दमादिपुरुषं तमहं भजामि नन्दचिन्मयरसप्रतिभावितावे तावेत्यैव निजरूपमयामरामि गोलोक एव निवसत्यखिलामभूतम् गोविन्दमादिपुरुषं तमहं भजामि प्रेमाजनचुरितभक्तिविलोचनेन शन्तं सदैव हृदयेषु विलोकयन्ति याक्षामसन्तरमचिन्त्य गुणस्वरूपम् गोविन्दमादिपुरुषं तमहं भजामि आदिमूर्तिषु कलानि रमेण तुष्टम् नानावतारमकरोतु वनेषु बिन्दु कृष्णस्वयं समवर्तयन् गोविन्दमादिपुरुषं तमहं भजामि यस्य प्रभा प्रभवतो जगदन्तकोटि कोटिस्वशेषवसुरादिविभूतिभिन्नम् तद्ब्रह्मनिष्कलमनन्तमशेषभूतम् गोविन्दमादिपुरुषं तमहं भजामि माया हि यस्य जगदन्ततथानि सूत्रे त्रैगुण्यतद्विषयवेदविधायमाना सत्त्वावलम्बितसत्त्वविशुद्धसत्त्वम् गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसात्मतयामनस्सु यात्रामिना प्रतिफलं स्मरतामुपेत्य लीलायितेन भुवनानि जयत्यजस्रम् गोविन्दमादिपुरुषं तमहं भजामि गोलोकनामि जनामि तरेषु तस्य
तीर्थश्चरेण गोविन्दमादिपुरुषं तमहं भजामि सृष्टि स्थिति प्रलय साधन शक्तिरेक चाये भयस्य भुवनानि विभक्ति दुर्गा इच्छानुरूपमपि यस्य च चेष्टतेष गोविन्दमादिपुरुषं तमहं भजामि श्रीरम्यतागतिविकार विशेषयोगा सञ्जायते न हि ततः कृतहस्ति हेतु यस्सम्भुतामपि तदा समुपैति कार्या गोविन्दमादिपुरुषं तमहं भजामि दीपाश्रिते मलिदशान्तरमभ्युपेत्य दीपायते विवृतहेतुसमानधर्म यस्तादृहेव हि च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि यः कारणार्णवजले भजति स्म योगम् निद्रामनन्तजगदण्डसरोमरूपम् आदानशक्तिमवलम्ब्य परं स्वभूतिम् गोविन्दमादिपुरुषं तमहं भजामि यस्यैकनिश्वसितकालमतावलम्ब्य जीवन्ति लोमविलसं जगदण्डनाथः विष्णोर्महासविहयस्य कलाविशेषु गोविन्दमादिपुरुषं तमहं भजामि बाष्पान्यताश्मशकलेषु निजेषु तेज स्त्रियं कियत्र कथयत्यपि तत्त्वतत्र ब्रह्मायेष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विनिधाय कुम्भ द्वन्द्वे प्रणामसमयेश गणाधिराज विघ्नान् विहन्तुमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निमहीगगनमम्बुमरुद्दिशश्च कालास्तथात्ममनसीति जगत्त्रयानि गोविन्दमादिपुरुषं तमहं भजामि यच्चक्षुरेष शबितं सकलग्रहाणा राजा समस्तशुरमूर्तिं क्षतेजः ब्रह्मादिकीटपटगावलयश्च जीवा यज्जत्तमात्रप्रकटप्रभाः गोविन्दमादिपुरुषं तमहं भजामि यस्त्वत्र गोपालवेन्द्रमहोस्वकर्म बन्धानुरूपफलवादनमाप्नोति कर्माणि निर्दहति किन्तु स भक्तिपाजा गोविन्दमादिपुरुषं तमहं भजामि यं क्रोधकामसहजप्रलयाति प्रीति वात्सल्यमोहगुरुगौरवसेव्यपाहै सञ्चिन्त्य तस्य सदृशं तनुमापुरेणे गोविन्दमादिपुरुषं तमहं भजामि श्रियकान्त परमपुरुषकल्पतरुणो द्रुमाभूमिश्चिन्तामयी वनमयी तोयममृतम् कथागानं नाट्यं गमनमपि वंशीप्रियसखी चिदानन्दं ज्योतिः परमवितराश्वाभ्यमपि च शयत्र शिरातीष्णवती सुरवीर्यश्च सुमहान् दिनेशादाप्यो वा भजति न कीर्तनापि समया अधीस्तेतं जीवं तमहं निहतो लोकविधियम् विदग्धस्ते सन्तक्षिति विरलाचालनविधये
सच्चिदानंद विग्रह अनादिरादिर गोविंद सर्वकारण कारण हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे
प्रशांत याला साफ करना कोई साफ करेगा
Krishna Hare Krishna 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 Hare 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 Rama Rama Hare Hare